द्वारकादु उंडु वीडियो తీసి अरविंदे भवं भवानी सहितं नमामि श्रीमदाचार्य चरणारविन्दाभ्यां नमः कर्पूरं गलनीराजनं दर्शयामि रक्षां धारयामि ओम तद्विष्णोः परमं पदं सदा पश्यन्ति सूरजः दिवेव चक्षुराततं तद्विप्राः स्वविपन्यवो जागृवां सस्समिन्धते विष्णोर्यत्परमं पदं यो वेदादौ स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिर्नस्य यः परः स महेश्वरः श्रीमदाचार्य चरणारविन्दाभ्यां नमः मन्त्रपुष्पं समर्पयामि। नमस्कार। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर श्रीमदाचार्य चरणारविन्दाभ्यां नमः नमस्कारान् समर्पयामि। प्रसन्नार्घ्यं करिष्ये। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नारायणाय विद्महे सुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीमदाचार्य चरणारविन्दाभ्यां नमः प्रसन्नार्घ्यं समर्पयामि। प्रार्थनां करिष्ये। सब लोग बोलिए। विद्या विनय संपन्नं वीतरागं विवेकिनं वन्दे वेदान्त तत्त्वज्ञं विधुशेखर भारतीं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रीमदाचार्य चरणारविन्दाभ्यां नमः मनोरथान् प्रार्थयामि। छत्रचामरादि समस्तोपचार पूजां समर्पयामि। अनया पूजया श्रीमदाचार्य चरणारविन्द देवताः प्रीयन्ताम्। Yeah.